वीरः हनूमान्। श्रीरामपट्टाभिषेकः। चैत्रशुक्लपञ्चम्यां रामः अयोध्यां परित्यज्य वनवासं प्रति प्रस्थितवान् आसीत्। चैत्रशुक्लचतुर्थ्यां 14 वर्षाणि समाप्तानि अभवन्। तदनन्तरदिने एव रामः भरद्वाजाश्रमं प्राप्तवान्। सः भरद्वाजमुनिं नमस्कृत्य पृष्टवान्, श्रीमन्, अयोध्यानगरं सुरक्षितं सुव्यवस्थितं च अस्ति खलु? भरतस्य राज्यपालनं सम्यक् प्रचलत् अस्ति खलु? अस्माकं मातरः सर्वाः कुशलिन्यः खलु? अयोध्यायाः प्रजाः सन्तोषेण जीवन्त्यः स्युः खलु? इति। तदा भरद्वाजः उक्तवान्, भरतः भवतः पादुकां पुरस्कृत्य राज्यशासनं कुर्वन् अस्ति। तपसि लीनस्य तस्य शरीरं जटाभिः आवृतम् अस्ति। भवतः प्रतीक्षां कुर्वन् अस्ति सः। अयोध्यायां सर्वे कुशलिनः सन्ति इति। सः मुनिः रामं प्रार्थितवान् यत् अद्य रात्रौ मम आतिथ्येन भवता अत्रैव स्थातव्यम्, श्वः अयोध्यां प्रति गन्तुं शक्यते इति। एतां प्रार्थनाम् अङ्गीकुर्वन् रामः हनूमन्तम् उद्दिश्य उक्तवान्, आञ्जनेय, भवता शृङ्गवेरपुरं गत्वा भिल्लराजः गुहः निवेदनीयः यत् शत्रून् पराजित्य अहम् आगच्छन् अस्मि इति। मम आत्मीयं मित्रं सः एतां वार्तां श्रुत्वा नितरां सन्तुष्टः भविष्यति। ततः अयोध्यां प्रति गन्तुं मार्गं सूचयिष्यति सः। भरतस्य विषये अपि सः वदिष्यति। अनन्तरं भवता भरतं द्रष्टव्यः। मम कुशलवार्तां निवेद्य अहं सीतालक्ष्मणाभ्यां सह प्रत्यागच्छन् अस्मि इत्यपि वार्तां निवेदयतु। सीतापहरणतः रावणसंहारपर्यन्तं यद्यत् प्रवृत्तं तत्सर्वं विस्तरेण भवान् तं निवेदयतु। एवं कथनसमये तस्य मुखं सुसूक्ष्मं परिशीलनीयं भवता। मया शत्रुसंहारः कृतः, असीमा कीर्तिः प्राप्ता, बलवन्ती मित्राणि प्राप्तानि। एतासां सर्वासाम् अद्भुतवार्तानां श्रवणतः तस्य हृदये कीदृशाः भावाः उत्पद्यन्ते इति भवता तस्य मुखावलोकनात् एव ऊहनीयम्। पितृपरम्परा प्राप्तं राज्यं पालयन् अस्ति सः। हस्तगतस्य राज्यस्य परित्यागे तस्य कष्टं भवेत् कदाचित्। तथा अस्ति चेत् राज्यं तस्मै एव दातुम् इच्छामि अहम्। अतः सर्वं निवेद्य तत्रत्यां परिस्थितिं सम्यक् परिशील्य भरतस्य अन्तरङ्गम् अवगत्य अविलम्बेन प्रत्यागन्तव्यं भवता इति। रामस्य अनुज्ञां प्राप्य हनूमान् मानवरूपं धृत्वा आकाशमार्गम् आश्रित्य अयोध्याम् उद्दिश्य प्रस्थितवान्। प्रथमं सः शृङ्गवेरपुरं प्राप्तवान्। तत्र गुहं दृष्ट्वा निवेदितवान् सः, प्रभुः श्रीरामः स्वस्य कुशलितां निवेदयितुं माम् आदिष्टवान् अस्ति। सीतालक्ष्मणसमेतः सः अद्य रात्रौ भरद्वाजाश्रमे स्थित्वा श्वः प्रातः ततः निर्गमिष्यति। अचिरात् एव तं द्रक्ष्यति भवान् इति। एवं रामगमनवार्तां निवेद्य गुहां तोषयित्वा ततः वेगेन नन्दिग्रामम् उद्दिश्य प्रस्थितवान् हनूमान्। नन्दिग्रामं परितः सुन्दराः वृक्षाः आसन्। नन्दनवने यथा तथा सौन्दर्यम् आसीत् तस्मिन् ग्रामे अपि। ततः अयोध्यानगरं घण्टाद्वयाभ्यन्तरे प्राप्तुं शक्येत। एतस्मिन् ग्रामे भरतस्य वासः। भरतः मृगचर्मं धृत्वा आश्रमं निर्माय ऋषिजीवनतुल्यं जीवनं यापयति स्म। स्नानादीनाम् अभावतः तदीयं शरीरं धूलिलिप्तम् आसीत्। केशाश्च जटारूपं प्राप्तवन्तः आसन्। कन्दमूलफलानि खादन् दिनानि यापयन् आसीत् सः।
नन्दिग्रामे तिष्ठन् सः मन्त्री पुरोहित सेनाध्यक्षाणां साहाय्येन राज्यभारं निर्वहन् आसीत्। भरतम् अनुकुर्वन्तः केचन नागरिकाः अपि वन्यवृत्त्या जीवन्तः नन्दिग्रामे वसन्ति स्म। भरतसमीपं गत्वा विनयेन नमस्कृत्य उक्तवान् हनूमान्, आर्य, श्रीरामः माम् आदिष्टवान् अस्ति यत् मम कुशलवार्तां निवेद्य आगच्छतु इति। भवतः चिन्तायाः अपगमनकालः आगतः। अचिरात् एव भवान् भवत्प्रजाः च नेत्रोत्सवं प्राप्स्यन्ति। रामः सीतापहारकं रावणं संहृत्य सीतां प्रतिप्राप्य बलशालिभिः मित्रैः सह अत्र आगच्छन् अस्ति। सीता लक्ष्मणः चापि तेन सह स्तः इति। एतां वार्तां श्रुतवतः भरतस्य असीमः आनन्दः। आनन्दातिरेकवशात् सः मूर्छां गतः। अल्पे एव काले सचेतनां प्राप्य सः हनूमन्तम् उक्तवान्, महाशय, भवान् चिरकालकाङ्क्षितां मधुरां प्रियां वार्तां निवेदितवान् अस्ति। न जानामि अहं यत् भवान् मानवः उत देवः कश्चन इति। प्रियतमवार्तां निवेदिता यत् तदर्थं भवते 1,00,000 धेनवः, 100 ग्रामाः, बहूनि अमूल्यानि आभरणानि, 14 कन्यकाः च उपायनरूपेण दीयन्ते इति। पादुके स्वीकृत्य चित्रकूटात् भरतस्य प्रत्यागमनानन्तरं यद्यत् प्रवृत्तं तत्सर्वं विस्तरेण भरतं निवेदितवान् हनूमान्। रामकथां विस्तरेण श्रुत्वा आनन्दम् अनुभवन् भरतः शत्रुघ्नम् आज्ञापितवान्, सर्वेषु देवालयेषु विशेषपूजाः उत्सवाः च प्रचलन्तु। सर्वे स्नानादिकं समाप्य शचीभूताः सन्तः विविधैः वाद्यैः, विविधैः पुष्पहारैः, विविधसुगन्धद्रव्यैः च सह रामं स्वागतीकर्तुम् अत्र आगच्छन्तु इति। शत्रुघ्नः भरतस्य आज्ञायाः प्रसारार्थं व्यवस्थां कृत्वा 1,000 सैनिकान् आहूय आज्ञापितवान्, नन्दिग्रामतः अयोध्यापर्यन्तं यः मार्गः अस्ति तत्र अल्पा अपि निम्नोत्ततया यथा न स्यात् तथा मार्गं त्वरया समतलं कुर्वन्तु। मार्गे सर्वत्र पुष्पाणि विकरन्तु। श्वः सूर्योदयात् पूर्वम् अयोध्यानगर्याः सर्वे मार्गाः, सर्वाणि गृहाणि च अलङ्कृतानि भवन्तु। राजमार्गे सर्वत्र पुष्पतोरणानि निर्मितानि भवन्तु। चन्दनसुगन्धद्रव्यादिभिः परिसरं सुगन्धमयं कुर्वन्तु। वर्णचूर्णैः रङ्गवल्लीं लेखयित्वा मार्गान् अलङ्कुर्वन्तु इति। रामागमनवार्तां यदा श्रुता तदा अयोध्यानगरे सन्तोषतरङ्गाः प्रसृताः। सर्वे क्रियमाणं कार्यं तत्रैव परित्यज्य रामदर्शनार्थं प्रस्थितवन्तः। केचन गजान् आरुह्य प्रस्थितवन्तः, पुनः केचन रथम् आरुह्य प्रस्थिताः। सामान्याः नागरिकाः तु शकटम् आरुह्य पादाभ्यां वा ततः प्रस्थितवन्तः। दृष्टिः, जयन्तः, विजयः, सिद्धार्थः, अर्थसाधकः, अशोकः, मन्त्रपालः, समन्त्रश्चेति अष्टमन्त्रिणः अपि रामस्य स्वागतार्थं प्रस्थितवन्तः। दशरथस्य पत्न्यः अपि वाहनानि आरुह्य रामदर्शनार्थं प्रस्थिताः। रामपादुकायुगलं शिरसि धृत्वा भरतः रामस्य स्वागतार्थम् अग्रे प्रस्थितवान्। पुरोहिताः, पुरप्रमुखाः, वणिनायकाः च हार सुगन्धद्रव्यादिकं गृहीत्वा तम् अनुसृतवन्तः। छत्रं, चामरं, सुवर्णदण्डः इत्यादीनि राजचिह्नानि गृहीत्वा सैनिकाः अपि भरतम् अनुसृतवन्तः। दीर्घसमयं यावत् प्रतीक्षा कृता चेदपि रामः यदा दृष्टिगोचरः न जातः तदा भरतः हनूमन्तम् उद्दिश्य पृष्टवान्,
अये वीरवर, वानरकुले जातः भवान् कुलप्रवृत्तेः अनुगुणं दुश्चेष्टां प्रदर्शयन् असत्यं तु न उक्तवान् खलु? रामस्य आगमनं सत्यम् एव खलु? एतावता अपि रामः किमर्थं दृष्टिगोचरः न जातः इति। तदा हनुमान् भरतम् उक्तवान्, भरद्वाजमुनिः वानराणां निमित्तं विशेषभोजनं व्यवस्थापितवान् अस्ति। आश्रमस्य उद्याने विकसितानि पुष्पाणि दृष्ट्वा समग्रा वानरसेना उत्साहयुक्ता जाता अस्ति। तत्र सध्यानं शृणोतु। अस्पष्टः वानरकोलाहलः श्रूयते खलु? प्रायः ते एतावता गोमतीनदीम् अतिक्रान्तवन्तः स्युः। पश्यतु, तत्र आकाशे पुष्पकविमानं मन्दम् आगच्छन् दृश्यते। कुबेरस्य तत् विमानम् इदानीं रामाधीनं जातम् अस्ति। तस्मिन् विमाने रामेण सह सीता, लक्ष्मणः, वानरराजः सुग्रीवः, राक्षसराजः विभीषणः इत्यादयः सन्ति। क्षणद्वाभ्यन्तरे तत् विमानम् अत्र उपस्थितं भविष्यति इति। अचिरात् एव विमानं जनानां दृष्टिगोचरं जातम्। तत्र पश्यतु, रामः आगच्छन् अस्ति इत्येषः जनानां कोलाहलः तत्र सर्वत्र व्याप्तः। रामे द्रष्टुम् इच्छन्तः सर्वे उत्थाय स्थितवन्तः। तेषां कातरता पराकाष्ठां गता आसीत्। विमानं भूमौ अतिष्ठत्। पुरतः दृश्यमानं रामं भक्त्या प्रणम्य उक्तवान् भरतः, अग्रज, निश्चिते अवधौ उपस्थाय अस्मान् सर्वान् तोषितवान् अस्ति भवान्। भवद्दर्शनतः वयं सर्वे कृतकृत्याः स्मः इति। रामः भरतं विमानम् आरोप्य सन्तोषेण आलिङ्गितवान्। भरतः लक्ष्मणम् आलिङ्ग्य कुशलप्रश्नं पृष्ट्वा सीतां नमस्कृतवान्। सर्वान् वानरवीरान् आलिङ्गनेन अभिवन्द्य सुग्रीवम् उक्तवान् सः, वयं 4 सहोदराः स्मः। भवान् अस्माकं पञ्चमः सहोदरः इति। ततः विभीषणं पश्यन्, यः कष्टकाले उपकारं करोति सः एव वास्तविकम् आत्मीयमित्रम्। भवतः साहाय्यम् अविस्मरणीयम् अस्ति इति उक्तवान्। शत्रुघ्नः रामं लक्ष्मणं च प्रणम्य सीताम् अपि श्रद्धया नमस्कृतवान्। रामः मातरं कौसल्यां भक्त्या नमस्कृतवान्। ततः सुमित्रां, कैकेयीम्, आचार्यं वसिष्ठं चापि नमस्कृतवान्। सर्वे नागरिकाः महता उत्साहेन रामं स्वागतीकृतवन्तः। भरतः पादुकायुगलं रामसमीपं नीत्वा स्वयं पादयोः धारयित्वा, अग्रज, अद्यावधि यत् राज्यं पालितं तत् भवते अर्पितवान् अस्मि। अयोध्यां प्रत्यागतवन्तं भवन्तं दृष्ट्वा अहं नितरां सन्तुष्टः अस्मि। मम जन्म सार्थकं जातम्। मम इच्छा पूर्णा। अहं कृतकृत्यः अस्मि इति उक्तवान्। तेन एव विमानेन रामः नन्दिग्रामं प्राप्तवान्। ततः रामः विमानात् अवतीर्णः। रामेण सह स्थिताः सर्वे अपि विमानात् अवतीर्णवन्तः। रामः विमानं सूचितवान् यत् भवान् कुबेरसमीपं गच्छतु इति। मन्त्री सुमन्त्रः स्वयं सारथ्यं वहन् रथम् आनीतवान्। रामस्य पट्टाभिषेकार्थं ज्योतिषिकैः मुहूर्तः निश्चितः। पट्टाभिषेकनिमित्तं रामः मङ्गलस्नानं कृतवान्। तावता एव सुग्रीव, हनुमदादयः अपि स्नानं समापितवन्तः आसन्। रामः रथे उपविष्टवान्। ततः सर्वे अयोध्यां प्रति प्रस्थितवन्तः। ततः पूर्वम् एव दशरथस्य मन्त्रिणः अयोध्यां प्राप्तवन्तः आसन्। गुरुणा वसिष्ठेन सह समालोच्य राज्याभिषेकस्य मुहूर्तं निश्चित्य योग्यं सन्नाहम् आरब्धवन्तः। रामः राजसभायां सुग्रीवस्य मित्रतां, हनूमतः अपूर्वं सामर्थ्यं,
तेन कृतानि विविधानि असाधारणानि कृत्यानि। युद्धे वानरैः प्रदर्शितम् अपूर्वं शौर्यं, विभीषणस्य आगमनं, तेन युद्धे कृतं साहाय्यं च विस्तरेण सभासदः निवेदितवान्। एतत् सर्वं श्रुतवतां सभासदाम् आश्चर्यस्य सीमा एव न आसीत्। ततः रामः दशरथस्य प्रकोष्ठं प्रविश्य पूर्वतनघटनाः सर्वाः स्मृतवान्। वानरादीनां व्यवस्थार्थं योग्या व्यवस्था उपकल्पिता। सुग्रीवः चतुरः सुवर्णकलशान् समर्थेभ्यः वानरेभ्यः दत्त्वा आज्ञापितवान्। श्वः प्रातःकालः पूर्वं चतुर्णां समुद्राणां जलं स्वीकृत्य अत्र उपस्थातव्यं भवद्भिः इति। जाम्बवान् हनूमान् वेगदर्शी वृषभः च कलशं गृहीत्वा ततः निर्गत्य 500 नदीनां जलम् आनीतवन्तः। एतावता एव चतुर्णां समुद्राणां जलम् अपि वानरैः आनीतम् आसीत्। ततः शास्त्रोक्तक्रमेण रामस्य राज्याभिषेकः प्रवृत्तः। रामः सीतया सह रत्नखचिते सिंहासने उपविष्टवान्। ऋत्विजः, पुरोहिताः, कन्यकाः, नागरिकप्रमुखाः, सैनिकप्रमुखाः च क्रमशः आगत्य अभिषेकं कृतवन्तः। शत्रुघ्नः रामस्य पार्श्वे तिष्ठन् छत्रं गृहीतवान्। सुग्रीवः रामस्य एकस्मिन् पार्श्वे स्थित्वा चामरेण वीजितवान्। रामस्य अपरपार्श्वे स्थित्वा चामरेण वीजितवान् विभीषणः। राज्याभिषेकस्य एतस्मिन् शुभे सन्दर्भे रामः ब्राह्मणेभ्यः वत्ससहिताः धेनुः, सुवर्णानि वस्त्राणि च दानरूपेण दत्तवान्। सः सीतायै एकं रत्नहारं दत्त्वा उक्तवान्, वानरेषु यः भवत्याः प्रियतमः तस्मै एतं हारं ददातु भवती इति। सीता हनुमते तं हारं दत्तवती। ततः रामः विविधवानरप्रमुखेभ्यः यथोचितानि उपायनानि दत्तवान्। एवं रामस्य राज्याभिषेकं समाप्य विभीषणः लङ्कां प्रत्यागतवान्। रामः भरतं युवराजपदे अभिषिक्तवान्। ततः योग्येन क्रमेण राज्यशासनम् आरब्धवान् च अनुवर्तते।